ॐ जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नो सूर्यप्रचोदयात्। जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नो सूर्यप्रचोदयात्। जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नो सूर्यप्रचोदयात्। जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नो सूर्यप्रचोदयात्। जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नो सूर्यप्रचोदयात्। जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नो सूर्यप्रचोदयात्। जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नो सूर्यप्रचोदयात्। जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नो सूर्यप्रचोदयात्। जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नो सूर्यप्रचोदयात्। जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नो
सूर्यप्रचोदयात् जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ आदित्याय विद्महे दिवाकराय धीमहि तन्नो सूर्यप्रचोदयात् ॐ तत्सत् सर्वे जनाः सुखिनो भवन्तु। ಎಲ್ಲರಿಗೂ ಮಕರ ಸಂಕ್ರಾಂತಿ ಹಬ್ಬದ ಹಾರ್ದಿಕ ಶುಭಾಶಯಗಳು.